ॐ गुरुभ्यो नमः। हरिः ॐ। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडशचापकन्याः। धर्मे त्रयोदश तदौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिताः क्रतुतुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः। शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम्। कामोपसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः। विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वया तज्जगदे मृदुहासभाजा। भीत्यालमङ्गज वसन्तसुराङ्गनाभः मन्मा सन्त्विहजुषध्वमिति ब्रुवानः। त्वौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्वपरिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते तद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनि पुनरुर्वशीताम्। पुनरुर्वशीतम् दृष्टोर्हि दृष्टोर्वशीं तव कथाञ्च निशम्य शक्रः हर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोन्धः नात्याधृतस्त्वयि कष्टमशान्तिरासीत्। येनौ व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपि शुने स्वसुताव्यमानीत्। क्रुद्धेशमर्दितमखः सतु कृत्तशीर्षः देवप्रसादितः राधतलब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं सप्तदशं दशकं ध्रुवचरितवर्णनम्।
उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्ट अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुष्यन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये धूरन्धुरुक्तिनिहतः सगतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां तत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानीनिरेत्य नगरात् किल पञ्चवर्षग सन्दृष्टनारदनिवेदितमन्त्रमार्गग त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरिङ्गतेन श्रीनारदेन परिसान्वितचित्तवृत्तौ बालस्वदर्पितमनाः क्रतुवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुञ्च वसिते दिगन्ते देवार्थितस्वमुदयत्करुणार्द्रचेताक त्वद्रूपछिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यां निमग्नमिव रूपरसायने ते दुष्टोषमानमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावत् विभूदविमलं प्रणुवन्तमेनम् आभाषथा स्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयग सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूषिते त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतघरे मे चिरं भवदनुग्रहपूर्णकामक हाते गते च वनमादृतराज्यभारक यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्या शान्त्या प्रसन्न हृदया धनदातुपेता त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतभिमानयातः मात्रा समन्ध्रुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोलधिस्त्वं पातालयाधिपनिरुन्धिममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं सप्तदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं ऋतुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्यौ व्यजनिसुतः सवेन नामा तद्दोषौ व्यथितमतिः स राजवर्यः तत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराध्यैरूपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन्
भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशाखलचरभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितात धोतोर्दण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः प्रथुरिति तापसोपदिष्टैः सूताद्यै परिणुत भावि भूरि वीर्यः वेनाद्या कबलितसम्पदन् धरिद्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवृत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानैयजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमकयेत्यनीचवेषः कृत्वाश्वन्तव तनयात् परोजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तम् वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वं दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि संशन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुस्सृक्षा निरतस्य शासना भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्धरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीष्मियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽभिपावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मया ययौ कृशा
कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चेतत्युतिः प्रचेतसान्तापदयाचतामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां हया रमध्वन्दशलक्षवत्सरीं सुतोऽस्तु दक्षोरनुदक्षिणा च मां प्रयास्यते ते न्यगतो मुदैवतान् ततश्यते भूतलरोधिनस्तरून् क्रुधादहन्तो द्रुहिणेन वारिताः द्रुमैष दत्तान्तनयामवाप्यतान् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथा विदः त्वमीशवातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयं विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियौ वृतस्य प्रियपुत्रभूतात् आग्निध्रराजादुदितो बिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूरिषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषचन प्रमोदः त्वयि त्रिलोकीभृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृदादमर्षात् ववर्षरास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेण व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवन्योगिवरा नवान्ये कपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्यवृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नामयी महीनात्मरसाभिलीनः शयुवृतङ्को मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरुवात नाथ
इति श्रीमन्नारायणीये ऋषभयोगीश्वचरितवर्णनं नाम विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम्। मध्योद्भवे भुवगिलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजि सर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्घर्षणात्मकमधीश्वर संशये त्वाम् भद्राश्वनाम कैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशेषतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचिललितात्मनि केतुमाल्ये लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैः शनिसेव्यमानम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम्। रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरकृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाह्वयमौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परिचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रियया धरन्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनभृष्टघरिष्टवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। यां यान्ति भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाधुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षे नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेकरूपमयि शाल्मलइन्दुरूपं द्वीपे भजन्ति कुशनामनि वह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्वभयवेष्वभविकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविरूषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम
एकविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् ग्रहाश्रमी। गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलाङ्कुलठां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमी भवन् पुनः दधौ भवन्नाम युते सुते रतिम्। समृत्युकाले यमराज किङ्करान् भयङ्करां श्रीनभिलक्षयन् धिया पुरामनाक्त्वत्स्मृतिवासनाबलात् जुहावनारायण नामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजापीतपटा मनोरमाः। अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी। विरातितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलं न्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्ड नमस्ति पण्डिताः। न निष्कृते क्यु विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा भभाषिरे। श्रुतिस्मृतिभ्या विहिता वृतादयः पुनन्ति पापन्ननुलन्ति वासनाम्। अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा भभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता स यदग्रही नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा भभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनम् दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गतान् इति प्रभो त्वत्पुरुषा भभाषिरे। इति ऋतैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्या न शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूवि तदा लसदष्टबाहुः तस्मै वरं दधिततां च वधूमसिग्नीं तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्मसत्ऋषिरनुग्रहमेव मेने
षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रहीणपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुख्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपतस्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्षा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि स लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रनुन्नः नूनं सरूप्य गिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वपुमगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रुरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दिदिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतुपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।